हरे कृष्ण। श्रीमद् भगवत गीता अध्याय 5 श्लोक संख्या 5। यत् संख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते, एकं संख्यं च योगं च, यः पश्यति स पश्यति। यत् संख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते, एकं संख्यं च योगं च, यः पश्यति स पश्यति। यत् संख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते, एकं संख्यं च योगं च, यः पश्यति स पश्यति। अनुवाद। जो यह जानता है कि विश्लेषणात्मक अध्ययन यानी सांख्य द्वारा प्राप्य स्थान भक्ति द्वारा भी प्राप्त किया जा सकता है, और इस तरह जो सांख्य योग तथा भक्ति योग को एक समान देखता है, वही वस्तुओं को यथारूप में देखता है।